जय जय श्री सुदर्शन इद न्यास दशकम स्टेप 4 श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि अहं मद्रक्षणभरो मद्रक्षणफलं तथा न मम श्रीपतेरेवेत्यात्मानं निक्षिपेद्बुधः अहं मद्रक्षणभरो मद्रक्षणफलं तथा न मम श्रीपतेरेवेत्यात्मानं निक्षिपेद्बुधः अहं मद्रक्षणभरो मद्रक्षणफलं तथा न मम श्रीपतेरेवेत्यात्मानं निक्षिपेद्बुधः न्यस्यां यकिंचन श्रीमन् अनुकूलोऽन्यवर्जितः विश्वासप्रार्थनापूर्वम् आत्मरक्षाभरं त्वयि न्यस्यां यकिंचन श्रीमन् अनुकूलोऽन्यवर्जितः विश्वासप्रार्थनापूर्वम् आत्मरक्षाभरं त्वयि न्यस्यां यकिंचन श्रीमन् अनुकूलोऽन्यवर्जितः विश्वासप्रार्थनापूर्वम् आत्मरक्षाभरं त्वयि स्वामी स्वशेषं स्ववशं स्वभरत्वेन निर्भरम् स्वदत्तस्वधिया स्वार्थम् स्वस्मिन्न्यस्यति मां स्वयम् स्वामी स्वशेषं स्ववशं स्वभरत्वेन निर्भरम् स्वदत्तस्वधिया स्वार्थम् स्वस्मिन्न्यस्यति मां स्वयम् स्वामी स्वशेषं स्ववशं स्वभरत्वेन निर्भरम् स्वदत्तस्वधिया स्वार्थम् स्वस्मिन्न्यस्यति मां स्वयम् श्रीमन्नभीष्टवरदत्वामस्मि शरणं गतः एतद्देहावसाने मां त्वत्पादं प्रापय स्वयम् श्रीमन्नभीष्टवरदत्वामस्मि शरणं गतः एतद्देहावसाने मां त्वत्पादं प्रापय स्वयम् श्रीमन्नभीष्टवरदत्वामस्मि शरणं गतः एतद्देहावसाने मां त्वत्पादं प्रापय स्वयम् त्वच्छेषत्वे स्थिरधियं त्वत्प्राप्त्येकप्रयोजनम् निषिद्धकाम्यरहितं कुरु मां नित्यकिङ्करम् त्वच्छेषत्वे स्थिरधियं त्वत्प्राप्त्येकप्रयोजनम् निषिद्धकाम्यरहितं कुरु मां नित्यकिङ्करम् त्वच्छेषत्वे स्थिरधियं त्वत्प्राप्त्येकप्रयोजनम् निषिद्धकाम्यरहितं कुरु मां नित्यकिङ्करम् देवी भूषणहेत्यादि जुष्टस्य भगवंस्तव नित्यं निरपराधेषु कैङ्कर्येषु नियुङ्क्ष्व माम् देवी भूषणहेत्यादि जुष्टस्य भगवंस्तव नित्यं निरपराधेषु कैङ्कर्येषु नियुङ्क्ष्व माम् देवी भूषणहेत्यादि जुष्टस्य भगवंस्तव नित्यं निरपराधेषु कैङ्कर्येषु नियुङ्क्ष्व माम् मां मदीयं च निखिलं चेतनाचेतनात्मकम्
स्वकैङ्कर्योपकरणम् वरद स्वीकुरु स्वयम् माम् मदीयम् च निखिलम् चेतनाचेतनात्मकम् स्वकैङ्कर्योपकरणम् वरद स्वीकुरु स्वयम् माम् मदीयम् च निखिलम् चेतनाचेतनात्मकम् स्वकैङ्कर्योपकरणम् वरद स्वीकुरु स्वयम् त्वदेकरक्ष्यस्य मम त्वमेव करुणाकर न प्रवर्तय पापानि प्रवृत्तानि निवर्तय त्वदेकरक्ष्यस्य मम त्वमेव करुणाकर न प्रवर्तय पापानि प्रवृत्तानि निवर्तय त्वदेकरक्ष्यस्य मम त्वमेव करुणाकर न प्रवर्तय पापानि प्रवृत्तानि निवर्तय अकृत्यानां च करणं कृत्यानां वर्जनं च मे क्षमस्व निखिलं देव प्रणतार्तिहर प्रभो अकृत्यानां च करणं कृत्यानां वर्जनं च मे क्षमस्व निखिलं देव प्रणतार्तिहर प्रभो अकृत्यानां च करणं कृत्यानां वर्जनं च मे क्षमस्व निखिलं देव प्रणतार्तिहर प्रभो श्रीमान् नियत पञ्चाङ्गम् मद्रक्षणभरार्पणम् अचीकरत् स्वयं स्वस्मिन् अतोऽहमिह निर्भरः श्रीमान् नियत पञ्चाङ्गम् मद्रक्षणभरार्पणम् अचीकरत् स्वयं स्वस्मिन् अतोऽहमिह निर्भरः श्रीमान् नियत पञ्चाङ्गम् मद्रक्षणभरार्पणम् अचीकरत् स्वयं स्वस्मिन् अतोऽहमिह निर्भरः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरम् विजयताम् भुवि श्रीमते निगमान्तमहादेशिकाय नमः।